नमो नमः। मम नाम शुभम मंडल। शिक्षाशास्त्रे द्वितीय वर्षस्य श्री सदाशिव परिसरस्य छात्रोऽस्मि अहम्। इदानीम् अस्माकं द्वितीयवर्षीय पाठ्यक्रमस्य तृतीयपत्र अंतर्गत समावेशित शिक्षा विषये तथा च तन्मध्यस्थ विविध आवश्यकतानां संप्रतय विषये किञ्चित् वच्मि। आदौ जानीमः पत्रविषयकं समावेशात्मक शिक्षा इति। आदौ अत्र शब्दद्वयस्य मेलनं भवति। एकमस्ति समावेशात्मक, द्वितीयमस्ति शिक्षा। शिक्षा तो मानवस्य आजीवन प्रचल्यमाना प्रक्रिया भवति। पुनः समावेशात्मक इत्युक्ते यत्र शिक्षा प्रक्रियायाम् उभय विशिष्ट बालक सामान्य बालकानां सम्मेलनं कृत्वा शिक्षा व्यवस्था प्रचलति। सा शिक्षा व्यवस्था एव समावेशात्मक शिक्षा व्यवस्था इति कथ्यते। तदनन्तरं प्रसंगं पश्यामः चेत् विविध आवश्यकतानां संप्रतयः। विद्यालये यत्र समावेशात्मक शिक्षा प्रचलति तत्र विशिष्टबालकाः सामान्यबालकाः अपि भवन्ति। तत्र सामान्यबालकानां कृते किमपि व्यवस्थायाः आवश्यकता अत्यधिकतया न भवति, परन्तु विशिष्टबालकाः ये सन्ति तेषां कृते केषाञ्चन आवश्यकतानाम् आवश्यकता वर्तते। किमर्थम् इत्युक्ते शिक्षायाः वास्तविकार्थः भवति यत् मानवस्य आन्तरिकशक्तीनां विकासः तथा मानवं सम्पूर्णरूपेण मानवतया प्रकटनम् इति। तत्र विशिष्टबालकानां कृते विविधाः आवश्यकताः उपयुज्यते। तेषु आवश्यकतासु वर्तन्ते यथा दैहिक आवश्यकता, सांवेगिक आवश्यकता, शिक्षागत आवश्यकता, सामाजिक आवश्यकता, व्यावसायिक आवश्यकता चेति। अत्र आदौ पश्यामः दैहिक आवश्यकता। दैहिक आवश्यकता इत्युक्ते विशिष्टबालकानां शरीरसंरचनाम् आधारीकृत्य सामान्यबालकतः किञ्चित् भिन्नरूपेण या व्यवस्था विशिष्टबालानां कृते सम्यक् भविष्यति सा व्यवस्था तेषां कृते प्रचलनीया भवति। इत्युक्ते तेषां दैहिक आवश्यकता अनुगुणं तेषाम् उपवेशनं गमनागमनम् इत्यादीनां व्यवस्था विद्यालये कुर्मः। तदनन्तरम् आगच्छति सांवेगिक आवश्यकता। सांवेगिक आवश्यकता इत्युक्ते केचन छात्राः स्मृतिशक्त्याः दुर्बलाः भवन्ति, अथवा इत्युक्ते सामान्यबालकतः किञ्चित् अधिकम् अथ च किञ्चित् न्यूनं परिलक्ष्यते। तत्र येषां संवेगे न्यूनता परिलक्ष्यते तेषां कृते विद्यालयपक्षतः काश्चन आवश्यकताः प्रदातव्यं भवति। किमर्थम् इत्युक्ते यतोहि विद्यालयस्य मुख्य उद्देश्यं भवति छात्रस्य सर्वाङ्गीणविकासः। तदर्थं विशिष्टबालानां मानसिकविकासाय सांवेगिकविकासाय व्यवस्था करणीया भवति। पुनश्च शिक्षागतव्यवस्था। शिक्षाक्षेत्रे कथं ते विशिष्टबालाः शिक्षा ग्रहीतुं समर्थाः भविष्यन्ति तथा च बाधारहितं शिक्षा प्राप्तुं समर्थाः भविष्यन्ति इति विषयम् आधारीकृत्य तेषां शिक्षागत आवश्यकता अपि पूरणं कर्तव्या भवति। तदनन्तरम् आगच्छति सामाजिक आवश्यकता। सामाजिक आवश्यकता इत्युक्ते किं? मानवः समाजे निवसति। समाजे ये विशिष्टबालाः सन्ति तेषां कृते काश्चन विशिष्ट आवश्यकताः अपि अपेक्षते। किमर्थम् इत्युक्ते ये सामान्यजनाः यथा समाजे निवसितुं शक्नुवन्ति तथा विशिष्टबालानां कृते प्रायशः सम्भवपरं न भवति। तेषां कृते एतादृशी व्यवस्था तथा च एतादृशी आवश्यकता परिकल्पनीया भवति यया तेषां सामाजिक आवश्यकता अपि परिपूर्णं भवितुम् अर्हति। तदनन्तरम् आगच्छति व्यावसायिक आवश्यकता। ये विशिष्टबालाः सन्ति तेषां कृते अपि कार्यक्षमकरणार्थं शिक्षाक्षेत्रे एतादृशानां विषयाणां समावेशं कुर्मः। येषाम् अध्ययनेन ते अपि व्यवसायं कर्तुं तथा च आत्मनिर्भरं भवितुं शक्नुवन्ति। एते भवति तेषां व्यावसायिक आवश्यकता।
विद्यालयेषु प्रधानशिक्षकः तथा सर्वकारपक्षतः अपि एतेषाम् आवश्यकतानाम् उपरि बलं दत्त्वा नियमं प्रणयनं कर्तव्यं भवति। धन्यवादः।